नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। तत्र संख्याविवक्षा निर्णयः आसीत् खलु। तत्र व्याख्याने कथमस्ति इति किञ्चित् पश्यामः। संगतिं दर्शयति संख्याप्रसंगादिति। कुत्रस्ति संख्याप्रसंगादिति? आरम्भपङ्क्तिः संख्याप्रसंगात् उद्देश्यविधेययोः संख्या विवक्षा विवक्षे निरूपयति इत्यस्ति। नाम संख्याप्रसंगो नाम कः इत्यस्य व्याख्यानं लिखति। अभेदेकत्वसंख्यानिरूपणावसरे कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते इत्यनेन विधेय कपिञ्जलपदार्थविशेषणतया त्रित्वसंख्यायाः विवक्षाप्रदर्शनात् तत्प्रसंगादित्यर्थः। चिन्तितं खलु। संख्याप्रसंगः नाम प्रकरणस्यास्य प्राक् किं प्रकरणम्? अभेदेकत्वसंख्या प्रकरणम्। तत्र किमुक्तं? कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते। अभेदेकत्वसंख्यायाः वृत्तौ भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते इति प्रसंगः आसीत्। तत्प्रसंगात् नाम संख्याप्रसंगः अस्ति इति कृत्वा इदं प्रकरणम् अत्र आरब्धम्। मूले यतः संख्यायाः, मूले यतः संख्यायाः नाम लक्ष्यानुरोधात् संख्यायाः तन्त्रातन्त्रे मते यतः। तस्य व्याख्यानमस्ति उद्देश्य विधेयगत संख्यायाः, उद्देश्य विधेयगत संख्यायाः लक्ष्यानुरोधात् विवक्षा अविवक्षे अतः पश्वेकत्वाधिकरण हेतूनाम् आश्रयणम् अनाकरम्। नाम वैयाकरण आकर ग्रंथ विरुद्धमित्यर्थः। पश्यन्तु, मीमांसकमतसारं बहु सरलतया लिखन्ति। उद्देश्य विधेयगत संख्यायाः, उद्देश्यगत संख्यायाः अविवक्षा खलु। ग्रहं सम्मार्ष्टि ग्रहे ग्रहेगत्वाधिकरण न्यायः। तत्र उद्देश्यगत संख्यायाः अविवक्षा कर्तव्या। तेन किं भवति? नवानां ग्रहाणां सम्मार्जनं भवति। यदि उद्देश्यगत संख्यायाः विवक्षा इति स्यात् एकस्यैव ग्रहस्य सम्मार्जनं स्यात्। अतः उद्देश्यगत संख्यायाः अविवक्षैव। एवं विधेयगत संख्यायाः विवक्षा तदेव सरलतया लिखन्ति। उद्देश्य विधेयगत संख्यायाः लक्ष्यानुरोधात्, नाम लक्ष्यानुरोधात् उद्देश्यगत संख्यायाः अविवक्षा। एवं लक्ष्यानुसारात् विधेयगत संख्यायाः विवक्षा। विधेयगत संख्यायाः विवक्षा कुत्र? विधेयगत संख्यायाः विवक्षा कस्मिन् वाक्ये? किमुदाहरणं? पशुना यजेत। उद्देश्यगत संख्यायाः अविवक्षायाः किं वाक्यं? ग्रहं सम्मार्ष्टि। तद् अधिकरणं नाम किं? ग्रहेकत्वाधिकरणम्। अत्र पशुना यजेत इत्यत्र पश्वेकत्वाधिकरणं। ग्रहेकत्वाधिकरणं पश्वेकत्वाधिकरणम्। उद्देश्य विधेयगत संख्यायाः लक्ष्यानुरोधात् विवक्षा अविवक्षा विवक्षे, नाम विवक्षा अविवक्षा। अतः पश्वेकत्वाधिकरणोक्त हेतूनां
आश्रयणम् अनाकरम् अतः पश्वेकत्वाधिकरणानां नाम पशुना यजेत पश्वेकत्वाधिकरणम् एवं ग्रहेकत्वाधिकरणम् इत्यत्र उक्तानां हेतूनाम् आश्रयणं न कर्तव्यम् कुतः तत् केषां मतरीत्या शाब्दिकमतरीत्या अनाकरम् इत्युक्ते वैयाकरण आकर ग्रन्थ विरुद्धम् तत्र स्मरन्ति वा विधेयगत संख्यायाः विवक्षा केषां मते मीमांसकानां मते उद्देश्यगत संख्यायाः अविवक्षा केषां मते इदं मतं कुत्र न पाल्यते वैयाकरणानां मते विधेयगत संख्यायाः विवक्षा अस्वीकारे कुत्र दोषः विधेयगत एकत्वमस्ति खलु विधेयगत एकत्वस्य विवक्षायां कुत्र दोषः भिन्नः इत्यत्र अतः विधेयगत एकत्वसंख्यायाः विवक्षानियमः शाब्दिकमते नास्ति एवं उद्देश्यगत संख्यायाः अविवक्षा स्वीकारे कुत्र दोषः धातोः इति अनन्तरम् आर्धातकस्य ड्वलादेः इदं न विस्मर्तव्यम् पश्वेकत्वादि इत्यत्र आदिपदेन कस्य ग्रहणं ग्रहेकत्वाधिकरणस्य ग्रहणं नाम पशुना यजेत पश्वेकत्वाधिकरणम् अनन्तरं ग्रहेकत्वाधिकरणम् उभयोः ग्रहणं पश्यन्तु अत्र बहु सरलतया लिखन्ति अधिकरणसारः पश्वेकत्वाधिकरणे विधेयगत संख्या विवक्ष्यते एवं अत्र सुस्पष्टं पश्वेकत्वाधिकरणे विधेयगत संख्या विवक्ष्यते किमर्थं विवक्षा कर्तव्या तेन पशुना यजेत इत्यत्र अनेक पशुकरणकः यागः न भवति एवं यदि विधेयगत एकत्वस्य विवक्षा न स्यात् अनेकानां पशूनां तत्र हननं स्यात् अतः अनेक पशुकरणकः यागः न भवति कुतः विधेयगत एक संख्यायाः विवक्षितत्वादेव पश्वेकत्वाधिकरणे विधेयगत संख्या विवक्ष्यते तेन पशुना यजेत इत्यत्र एकत्वसंख्या विशिष्ट पशुकरणकः यागः इति बोधः भवति तेन अनेक पशुकरणकः यागः न भवति इति पश्वेकत्वाधिकरणन्यायः सारः ग्रहेकत्वाधिकरणस्य किं कः सारः ग्रहेकत्वाधिकरणे च उद्देश्यगता संख्या न विवक्ष्यते कदापि न विस्मर्तव्यम् इंजेक्ट करणीयं शरीरे इंजेक्ट कर्तव्यं विधेयगत एकत्वस्य विवक्षा उद्देश्यगत एकत्वस्य अविवक्षा रात्रौ त्रिवादने शयनं गाढनिद्रायां भवामः उत्थाप्य प्लस् इण्टु प्लस् किं भवति वदन्ति वा न वा प्लस् इण्टु प्लस् मैनस् इण्टु मैनस् मैथमेटिक्स् अस्ति खलु मैनस् इण्टु मैनस् किं प्लस् इण्टु मैनस् इति निद्रायामः चेदपि वदामः खलु 2 2s are 4 4 4s are तत्र निद्रायामपि क्लेशः नास्ति खलु तथा इंजेक्ट करणीयं रात्रौ शयनं कुर्मः खलु राक्षसी भवति खलु राक्षसी नाम फोन् तत्तु न स्वीकृत ब्रह्मराक्षसः पदार्थः ब्रह्मपदार्थः न ब्रह्मराक्षसपदार्थः तत् रात्रौ शयनकाले एवं कुर्मः अध्ययनं कुर्मः तद् अकृत्वा एवं लक्ष्यानुसारात् संख्यायाः तन्त्रातन्त्रे मते यतः सर्वत्र शयने छात्रावासात् यदा अत्र प्रविशन्ति तदा मननं बात्रूम् मध्ये स्नानं कुर्वन्ति राम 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 हरे हरे न लक्ष्यानुसारात् संख्यायाः नाम तेन किं भवति तत्रैव लग्नता भवति अवगतं वा यदा यानेन वयं गच्छामः
तदापि यावत्पर्यन्तम् अस्माकम् अत्र दृढता नायाति तावत्पर्यन्तम् इदमेव चिन्तनम् एवं न वा तथा क्रियते चेदेव इञ्जेक्ट् भवति तत्र रुधिरमायाति चेत् किं भवन् ऐवण्ड्रुलिके ओङ्कय्योचित् भाव्यं तत्र तथा यत्नः कर्तव्यः अतः उद्देश्यगतसङ्ख्यायाः अविवक्षा विधेयगतसङ्ख्यायाः विवक्षा इति द्वयोः अधिकरणयोः सारः इति पश्यन् ग्रहेकत्वाधिकरणे च उद्देश्यगतसङ्ख्या न विवक्ष्यते अतएव नाम उद्देश्यगतसङ्ख्यायाः अविवक्षावशादेव ग्रहं सम्मार्ष्टि इत्यादिना विहितः सम्मार्गः नवानामपि ग्रहाणां सिद्ध्यति इति सिद्धान्तितम् यदि उद्देश्यगतसङ्ख्यायाः विवक्षा कुर्मः यदि विवक्षा स्यात् एकस्यैव ग्रहस्य सम्मार्जनं स्यात् अतः तस्याः संख्यायाः अविवक्षा अतः समेषां ग्रहाणां सम्मार्जनं भवति इति तत्तु अयुक्तम् तत्तु नाम मीमांसकमतं यद्वर्तते तत्तु अयुक्तं केषां मते शाब्दिकानां मते तादृश नियमाङ्गीकारे मानाभावात् किन्तु लक्ष्यानुसाराद् व्यवस्था अस्माकं शाब्दिकानां मते सर्वथा लक्ष्यानुसाराद् व्यवस्था लक्ष्यं दृष्ट्वा व्यवस्था कर्तव्या लक्ष्यानुसारात् व्यवस्था भवति क्वचित् विधेयगतापि संख्या अविवक्षिता भवति विधेयगत संख्या अविवक्षिता नाम विधेयगता संख्या विवक्षिता मीमांसकमते विधेयगता संख्या अविवक्षिता किमुदाहरणं भिन्नः छिन्नः इत्यादीनि कदाचित् उद्देश्यगतापि सा विवक्षिता उद्देश्यगता संख्यापि विवक्षिता भवति एवम् आदिपदग्राह्यमाह नाम पश्वेकत्वादि आदिशब्देन किं ग्राह्यं ग्रहेकत्वादिकरणं तद् अन्ते उक्तं मूले तद् आदिपदग्राह्यमाह ग्रहं सम्मार्ष्टि इति मूले संख्याग्रहणं विशेषणपरम् इत्याशनेयाः उद्देश्यगत विशेषणेनेति कुत्र ग्रहं सम्मार्ष्टि इत्यत्र उद्देश्यग्रहगतम् एकत्वम् अविवक्षितम् उद्देश्यग्रहगतम् एकत्वम् अविवक्षितम् एकत्वस्य विवक्षितत्वात् कुत्र अनन्तरं तत्र प्रमाणं किमस्ति उद्देश्यगत एकत्वस्य अविवक्षा इत्यत्र प्रमाणं किमस्ति धातोः इति सूत्रम् धातोः इति एकत्वस्य विवक्षितत्वात् मूलम् अस्तु मूलं श्वः पुनः पठामः धातोरित्यधिकारे धातु उद्देश्येन प्रत्ययाः विधीयन्ते धातोः इत्यधिकार तत्र धातोः इत्यधिकार सूत्राणि सन्ति बहूनि सन्ति परन्तु अत्र धातोः तिङधिकारे धातोः इत्यधिकारे किमुद्दिश्य प्रत्ययाः विधीयन्ते धातुं नाम एकं धातुम् उद्दिश्य प्रत्ययः विधीयते धातोः इत्यधिकारे किमुद्दिश्य धातुम् उद्दिश्य धातुउद्देशेन प्रत्ययाः विधीयन्ते तत्र धातुविशेषणीभूत एकत्वस्य विवक्षणात् यदि मीमांसकमतम् अत्र यदि स्यात् किं मतम् उद्देश्यगतम् एकत्वम् अविवक्षणीयम् इति मतं यदि शाब्दिकमते स्यात् तदा धातोः इत्यत्र एकत्वं न स्वीक्रियते एकत्वस्य विवक्षा नास्ति एकत्वस्य अविवक्षा अतः भूयेधा स्पर्धा इति धातु समुदायात् प्रत्ययोत्पत्तिः स्यात् तत्र धातुः इत्युक्ते इदानीं भवति इत्यस्ति भूसत्तायाम् एधवृद्धौ स्पर्धसङ्घर्षे इत्यस्ति खलु तत्र धातुपुष्टिः अपेक्षिता एं खलु धातुपुष्टिः नास्ति चेत् चलितुं न शक्यते किमपि कर्तुं न शक्यते खलु अतः अस्माकम् अत्र धातूनां पुष्टिः नाम कथं पठनीयं धातवः कथं पठनीयाः
भवति बभूव भविता भविष्यति भवतु अभवत् भवेत् भूयात् अभूत् अभविष्यत् दश लकाराः खलु दशसु लकारेषु प्रथमपुरुषः कः इति ज्ञातव्यः भवति बभूव भविता भवति बभूव भविता भविष्यति भवतु अभवत् भवेत् भूयात् अभूत् अभविष्यत् तत्तु तत्तल्लकारस्य प्रथमपुरुषज्ञानम् अस्ति चेत् तत्तल्लकारेषु रूपाणि कथं भवन्ति इति वक्तुं शक्यते यदि भूधातोः समग्ररूपाणि आयान्ति चेत् परस्मैपदधातुषु समस्तरूपाणि आयान्ति एवं एधते एधाञ्चक्रे एधिता एधिष्यते एधताम् ऐधता एधेता एधिशिष्टा ऐधिष्टा ऐधिष्यत एवं अनन्तरधातु कः स्पर्धते अस्पर्धे स्पर्धिता स्पर्धिष्यते स्पर्धताम् अस्पर्धता स्पर्धेत स्पर्धिशिष्टा अस्पर्धिष्टा अस्पर्धिष्यत अतः तत्तल्लकाराणां ज्ञानम् आवश्यकम् अतः प्रकृते भूयेध स्पर्ध समुदायात् प्रत्ययोत्पत्तिः न भवति कुतः धातोः इति एकत्वस्य विवक्षितत्वात् अतः उद्देश्यगतम् एकत्वम् अत्र विवक्षणीयम् कुत्र अत्र नाम शाब्दिकमते धातोः इत्यधिकारे धातुउद्देश्येन प्रत्ययाः विधीयन्ते तत्र धातुविशेषणीभूत एकत्वस्य विवक्षणात् अतएव द्वेदस्पर्ध इत्यादि धातु समुदायात् न प्रत्ययोत्पत्तिः अतएव नाम उद्देश्यगत एकत्वस्य विवक्षावशादेव भूयेधा स्पर्धा इति धातु समुदायात् प्रत्ययोत्पत्तिः न भवति अत्रार्थे मीमांसक सम्मतिमाह अत्र किं सम्मतिं दत्तवन्तः उक्तञ्च उत्पद्येत समस्तेभ्यो धातुभ्यः प्रत्ययो यदि तदा सर्वैर्विशिष्येत द्वन्द्वोत्पन्न सुबर्थवत् धातोः इति एकत्वस्य अविवक्षणात् नाम धातोः इति एकत्वस्य अविवक्षणात् नाम यदि मीमांसकमतस्य पालनं यदि स्यात् मीमांसकमतं किमस्ति उद्देश्यगत एकत्वस्य अविवक्षा यदि स्यात् समस्तेभ्यः भेदस्पर्ध इत्यादि समुदितेभ्यः नाम धातु समुदायात् तिङ् प्रत्ययः उत्पद्येत नाम भूयेधा स्पर्ध इति समुदायात् तिङ् प्रत्ययस्य उत्पत्तिः यदि तदा सः प्रत्ययार्थः भवति मिलित्वा एव प्रत्ययार्थः भवति कथं द्वन्द्वसमुदायात् उत्पन्न सुबर्थः तद्घटकपदार्थैः सर्वैर्यथा विशिष्येत नाम द्वन्द्व रामकृष्णार्जुनैः रामस्य कृष्णश्च अर्जुनश्च द्वन्द्वसमासेपि एवं भवति खलु तद्वत् द्वन्द्वोत्पन्न सुबर्थवत् तथा सर्वैरपि धात्वर्थैर्विशिष्येते इति कारिकार्थः इति प्रश्नः द्वितीयं समाधानं किमुक्तं मूले आर्धधातुकस्येड्वलादेः इत्यत्र वलादेरित्यस्य विवक्षितत्वाच्च नाम प्रथमप्रश्ने प्रथमसमाधाने अस्वारस्यम् अस्ति इति कृत्वा द्वितीयं समाधानं तर्हि प्रथमप्रश्ने किम् अस्वारस्यं कः दोषः आसीत् भूयेधा स्पर्धा इति समुदायात् प्रत्ययोत्पत्तिः इत्युक्तं नाम धातुत्वं एकस्मिन्नेव भवति धातुसंज्ञा भू इत्यत्रैव भवति एधा इत्यत्रैव भवति स्पर्धा इत्यस्यैव भवति समुदाये न भवति न्यायः अस्ति खलु प्रत्येकं तत्र वाक्यापरसमाप्तिः प्रत्येकमप्यस्ति समुदायेऽप्यस्ति अतः अत्र धातुत्वम् एकस्मिन्नेव भवति धातुसमुदाये धातुसंज्ञा न भवति स्वाङ्गसमुदाये स्वाङ्गत्वं न भवति धातुसमुदाये धातुत्वं न भवति अतः कथम् अयं दोषः भवितुमर्हति इति अस्वारस्यं तदेव लिखति ननु इदम् अयुक्तम् इदं नाम धातोः इति एकत्वस्य
अविवक्षा यदि स्यात् धातु समुदाये भूयेधा स्पर्धा इति समुदायात् प्रत्ययोत्पत्तिः भवति इत्युक्तं खलु तत् अयुक्तम् कुतः ध्वादीनां प्रत्येकं क्रियावाचकत्वेपि प्रत्येकं नाम भू इत्यस्यैव क्रियावाचकत्वं एधा इत्यस्य क्रियावाचकत्वं स्पर्धा इत्यस्य क्रियावाचकत्वं न तु भूयेधा स्पर्धा इति समुदायस्य क्रियावाचकत्वं नास्ति ध्वादीनां प्रत्येकं क्रियावाचकत्वेपि द्वेद स्पर्धेति समुदायस्य क्रियावाचकत्वाभावेन क्रियावाचकत्वं नास्ति चेत् किं नायाति धातुत्वं नायाति लक्षणं किं क्रियावाचकत्वे सति भ्वादिगणपठितत्वं धातुत्वम् अतः क्रियावाचकत्वाभावेन धातुत्वाभावात् ततः प्रत्ययोत्पत्त्ययोगात् अतः दोषः नास्ति इति चेत् द्वितीयं समाधानं वदति आर्धधातुकस्येति नाम आर्धधातुकस्येद्वलादेः इत्यत्र अनुवाद्य आर्धधातुक विशेषणस्य वलादित्वस्य विवक्षितत्वात् आर्धधातुकस्येद्वलादेः सूत्रेण इडागमः विधीयते खलु वलादित्वं यदि उद्देश्यं खलु उद्देश्यस्य यदि अविवक्षानीमः स्यात् वलादेः इति पदं व्यर्थं स्यात् एवमेव प्रपट्या इत्यत्र इडागमः भवेत् अतः अन्यथा तदुपादानस्य वैयर्थ्य प्रसंगः तदुपादानस्य नाम वलादेः इति पदस्य व्यर्थं स्यात् तदु उपादानस्य वैयर्थ्य प्रसंग प्रपठ्या इत्यादौ इडापत्तिश्च प्रपठ्या इत्यत्र इडापत्तिः प्रपूर्वक पठतातो प्रौढमनोरमायामस्ति तेन प्रपठ्या इत्यादौ वलादिलक्षणः इट् न भवति एवञ्च अत्र मीमांसकमते यः नियमः स्वीकृतः स च नियमः अत्र न परिपालनीयः एवञ्च इदानीं किम् आगतं विधेयविशेषणं नाम विधेयगतम् एकत्वं विवक्षणीयमेव उद्देशगतम् एकत्वम् अविवक्षणीयमेव इति आगतं परन्तु विधेयगतम् एकत्वं यदि विवक्षितं चेत् कुत्र दोषः इत्युक्तं भिन्नः इत्यत्र नकारद्वैलाभः न भवति कथं रदाभ्यां निष्ठातो नः पूर्वस्य जितः सूत्रेण नकारः विधीयते भिद्युधातोः निष्ठाप्रत्यये भिद्युता इति स्थिते तकारस्य अनेन सूत्रेण नकारादेशे भिद्युना इति जाते धातुनिष्ठतकारस्यापि नकारे भिन्नुना भिन्नः इति रूपं भवति यदि मीमांसकमतं यदि स्यात् विधेयकतेकत्वस्य विवक्षानीमः यदि शाब्दिकमते स्यात् अत्र किं विधीयते नकारः विधीयते अतः अत्रापि एकत्वस्य विवक्षणात् भिन्नः इत्यत्र नकारद्वय लाभः न स्यात् अतः भिन्नः इत्यादि रूपसिद्ध्यर्थं मीमांसकमतम् अत्र न परिपालनीयम् इति स्थितिः परन्तु अनन्तरं किं जातं यदि एवं स्यात् भिन्नः इति रूपसम्पादनार्थं विधेयगत एकत्वस्य विवक्षा न स्वीकर्तव्या विधेयगत एकत्वस्य अविवक्षा कुतः लक्ष्यानुसारात् किं लक्ष्यम् अस्माकं भिन्नः चिन्नः इति लक्ष्यानुसारात् विधेयगत एकत्वस्य अविवक्षा विधेयगत एकत्वस्य विवक्षा मीमांसकानां मते विधेयगत एकत्वस्य अविवक्षा अस्माकं मते कुतः भिन्नः इत्यादि रूपसिद्ध्यर्थं तर्हि कश्चन पुनः वैयाकरणः पृच्छति मीमांसकः पृच्छति भो भवान् किं वदति विधेयगत एकत्वम् अविवक्षितं वा भवतु भिन्नः तर्हि शुद्ध्युपासः इत्यत्र भवान् किं करोति तत्रापि अणादेशः विधीयते खलु तत्रापि अनेक यकाराणाम् आपत्तिः स्यात् खलु अतः शुद्ध्युपास्यः इत्यत्र अनेक यकारवारणार्थं विधेयगतसंख्या विवक्षणीया विधेयगतसंख्या विवक्षणीया चेत् भिन्नः इत्यत्र नकारद्वयलाभः उभयतस्पाशा रज्जुः अत्र गच्छामश्चेत् कूपः अत्र गच्छामश्चेत् सर्पः किं कर्तुं शक्यते भिन्नः इति रूपसाधनार्थं विधेयगतसंख्या अविवक्षा तर्हि शुद्ध्युपास्यः इत्यत्र अनेकयकारवारणार्थं विवक्षा तर्हि शुद्ध्युपास्यः इति सिद्ध्यति
भिन्नः इत्यत्र तु दोषः तदवस्थ एव चेत् विधेयविशेषणं सर्वत्र विवक्षितमेवेति मीमांसकमतं दूषयति एवमिति तन्नियमाङ्गीकारे बाधकं दर्शयति कुत्र तन्नियमाङ्गीकारे नाम विधेयगतेकत्वनियमाङ्गीकारे एकत्वस्य अविवक्षा नियमाङ्गीकारे विधेयगतेकत्वस्य विवक्षा तेषां मते भिन्नः इति नाम भिदिर्विदारणे धातुः कः भिदिर् किम् अवशिष्यते भिदिर् इत्यत्र भिद् कथम् अनुबन्धलोपः भिदिर् इत्यस्ति धातुः कः नाम किम् अवशिष्यते भिद् किं गच्छति इर् केन न इर इत्संज्ञा वाच्या भिदिर् छिदिर् इत्यादि स्थलेषु इर इत्संज्ञा वाच्या इर् खलु इरः इत्संज्ञा वाच्या तत्र इरितो वा इति अङ्विकल्पः अङ्गी रूपद्वयं भवति अवगतं वा इर इत्संज्ञा वाच्या इति वार्तिकेन तस्य इर् इत्यस्य इत्संज्ञा भवति एवञ्च भिदिर् विदारणे विदारणं नाम भेदनं तृणः भवति खलु तृणं वेद एवं द्विधा करणं विदारणे भिदिर्विदारणे इति धातोः निष्ठायाम् अनेन उभयत्र नत्वे रूपमिदम् अनेन नाम अनेन सूत्रेण किं सूत्रेण तदाभ्यां निष्ठातो नः पुरतः सूत्रेण उभयत्र नत्वे नाम प्रत्ययतकारस्य धातुदकारस्य च नत्वे रूपमिदम् ना इत्यत्र नाम ना इत्यत्र नाम रदाभ्यां निष्ठातो नः ना इत्यत्र विधेयगत विधेय विशेषण एकत्व विवक्षणे एकत्व संख्या विशिष्टः नकारः स्यात् अर्थं वा यदि मीमांसक मतस्य पालनमत्र स्यात् रदाभ्यां निष्ठातो नः इत्यत्र कः अर्थः स्यात् विधेयगत एकत्वस्य विवक्षा अस्ति खलु अतः एकत्व संख्या विशिष्टः नकारः स्यात् तर्हि भिन्नः इत्यत्र रूपद्वयं न स्यात् पुनः पृच्छति अस्तु इदं मतं भवतु अत्र एकत्व विधेयगत एकत्वस्य विवक्षा भवति चेदपि भिन्नः इति रूपं सिद्ध्यति कथमिति चिन्तितं चग्रहणात् तदेव पृच्छति ननु रदाभ्यां निष्ठातः इत्यत्र रदाभ्यां परस्य निष्ठातकारस्य नकारः स्यात् धातुदकारस्य नकारः स्यादिति वाक्यभेदाश्रयणेन द्वयं लभ्यते खलु द्वयं नाम नकारद्वयं लभ्यते खलु अतः मीमांसकमतस्वीकारेऽपि किं बाधकं तव का असूया तव स्वीक्रियताम् असूया नाम का गुणेषु दोषाविष्करणम् असूया क्रोध द्रुह ईर्ष्यासूयार्थानां यं प्रति कोपः गुणेषु दोषाविष्करणं किम् अस्माकं मतं मास्तु मास्तु सर्वथा भवान् वदति का असूया तव चेत् तत्र उच्यते आद्गुणः इत्यादाविव आद्गुणः इति किमस्ति तत्र एकः पूर्वपरयोः इति सूत्रम् इदं लक्षणं लिखितं वा स्वस्थले लक्ष्यसंस्कारकः तत् लिखन्तु स्वस्थले स्वस्थले लक्ष्य संस्कारक वाक्यार्थ बोधाजनकत्वे सति स्वस्थले लक्ष्य संस्कारक वाक्यार्थ बोधाजनकत्वे सति स्वोत्तरवर्ती स्वोत्तरवर्ती विधिशास्त्रैक विधिशास्त्रैक वाक्यतापन्नत्वम् स्वस्थले लक्ष्य संस्कारक वाक्यार्थ बोधाजनकत्वे सति
स्वोत्तरवर्ति विधिशास्त्रैकवाक्यतापन्नत्वम् नाम यत्र अधिकारसूत्रं भवति तत्स्थले तस्य उपयोगः नास्ति। उदाहरणं पश्यन्तु, कारके अधिकारसूत्रम् अस्ति, तत् उत्तरसूत्रेषु अधिकारत्वेन गच्छति। कारकं कर्मसंज्ञं स्यात्। यत्र कुत्रापि अधिकारसूत्रं यत्र वर्तते स्वस्थले तस्य उपयोगः नास्ति। स्वस्थले लक्ष्यसंस्कारक वाक्यार्थ बोध अजनकत्वेपि इत्युक्ते प्रयोजनाभावेपि स्व उत्तरवर्ति अनन्तरसूत्रेषु अधिकारत्वेन गत्वा नाम अहमस्मीति कारकं कारके अधिकारसूत्रं गच्छति। तेन साकं नाम विधिवाक्ये विधिशास्त्रेण साकम् एकवाक्यतां प्राप्य विधिवाक्यार्थबोधं जनयति अधिकारसूत्रं नाम कारकं कर्मसंज्ञं स्यात्। एवम् एकः पूर्वपरयोः अवर्णात् अचिपरे पूर्वपरयोः स्थाने गुणः स्यात्। पूर्वपरयोः स्थाने वृत्तिः स्यात् इति तत् सर्वत्र सूत्रेषु अधिकारत्वेन गच्छति। इदानीं किमर्थम् एकः पूर्वपरयोः सूत्रे एकग्रहणं किमर्थम् इति संशयः। देवा इन्द्रः इत्यस्ति, कः सन्धिः? देवेन्द्रः। तत्र देवा इत्यत्र एकः स्थानी, इन्द्रः इत्यत्र द्वितीयः स्थानी। अतः स्थानिद्वयसत्वात् आदेशद्वयेन भाव्यं खलु। अतः तत्र आदेशद्वयवारणार्थम् एकः पूर्वपरयोः स्थाने एकः आदेशः भवति इत्युक्तम्। इदानीं पृच्छति पूर्वपक्षी, तदर्थम् एकग्रहणं किमर्थं भोः? तत्र आद्गुणः इति सूत्रेण गुणः विधीयते खलु। विधेयगत एकत्वसंख्यायाः विवक्षा नियमः अस्ति खलु मीमांसकानां मते। अतः उपा इन्द्रः इति स्थिते एकग्रहण अभावेपि विधीयमानस्य गुणस्य विवक्षावसादेव एक एव गुणः भवति। तर्हि स्थानिद्वयसत्त्वेपि एक एव आदेशः भवति। एवं सिद्धे सति एकग्रहणं किमर्थम् इति चेत् एकग्रहणसामर्थ्यात् किं ज्ञायते? स च नियमः अत्र न परिपाल्यते। एवं पश्यन्तु, आद्गुणः इत्यादौ एकत्वविवक्षयैव उपपत्तौ नाम विधेयगत एकत्वस्य विवक्षावशादेव स्थानिद्वयसत्त्वेपि एक एव आदेशः भवति। उपपत्तौ एकः पूर्वपरयोः इत्यत्र एकग्रहणवैयर्थ्यापत्तेश्च। अतः एकग्रहणसामर्थ्यात् तत्र विधेयगत एकत्वसंख्या नियमः विधेयगत एकत्वसंख्या विवक्षा नियमः अत्र शास्त्रे न परिपाल्यते। अत्र गंगोदकमित्यादौ पश्यन्तु, गंगोदकमित्यादौ स्थानिभेदेन आदेशद्वय प्रसक्तौ। अत्र गंगोदकं दत्तं, गंगावदकमिति स्थिते स्थानिद्वयमस्ति, अतः आदेशद्वयेन भाव्यं। स्थानिभेदेन आदेशद्वय प्रसक्तौ तद्वारणेन उभयोरपि नाम उभयोरपि स्थानिनोः एक आदेश संपादनाय सूत्रे एकग्रहणं क्रियते। एवं स्पष्टमस्ति खलु। विधेय विशेषणस्य एकत्वस्य विवक्षणे तु आद्गुणः इत्यनेनैव एकादेश लाभेन पुनः एकग्रहणं वैयर्थ्यापत्तेरित्यर्थः। एवञ्च एतावत्पर्यन्तं किमागतं? विधेयगतम् एकत्वं न विवक्षणीयम्। विधेयगतम् एकत्वं न विवक्षणीयम् अस्माकं मते। विधेयगतम् एकत्वं विवक्षणीयं, परन्तु स च दोषः तथैव अस्ति। विधेयगत एकत्वस्य अविवक्षापक्षे शुद्ध्युपास्यः, विधेयगत एकत्वस्य इद अविवक्षा स्यात् शुद्ध्युपास्यः इत्यत्र अनेक यकारापत्तिः। अतः अन्यः दोषः कथमस्ति? भिन्नः इत्यत्र नकारद्वयलाभः न स्यात्। अतः तत् दोषः अस्ति, स्थापनीयः। तत् समाधानं वदति। ननु पश्वेकत्वादिहेतूनां जैनिनि सम्मतत्वात् आश्रयणम् अनाकरम् इत्यसङ्गतम्। अतः विवक्षितार्थमाः शब्दार्थस्तु इति। नाम शब्दार्थस्तु नाम
लक्ष्यानुरोधात् संख्यायाः तन्त्रातन्त्रे मते यतः पश्वेकत्वादिहेतूनामाश्रयेण मनाकरम् इति कारिकायाः सरलार्थः कः इति चेत् संख्यायाः लक्ष्यानुरोधात् तन्त्रातन्त्रे यतो मते अतः पश्वेकत्वादिहेतूनाम् आश्रयणम् अनाकरम् अनाकरं नाम न अस्मत् सिद्धान्त सिद्धम् आदिना ग्रहेकत्व संग्रहः कुत्रापि ग्रहेकत्वाधिकरणं नागतं पश्वेकत्वादि आदिशब्देन ग्रहं सम्मार् ग्रहेकत्वादिकरणस्य ग्रहणम् जातं खलु एवञ्च भिन्नः इत्यत्र दोषः तदवस्था एव अस्ति तत्र वदति विकोयणचि इत्यत्र विधेयगत एकत्व विवक्षायां भिन्नः इत्यत्र नकारद्वयवद् अनन्तयकाराद्यापत्तिः यदि विधेयगत एकत्वस्य विधेयगत एकत्व अविवक्षा स्यात् भिन्नः इति रूपं सिद्ध्यति सुध्युपास्यः इत्यत्र अनन्त यकार यकारादेशाः भवन्ति ननु विधेय विशेषणस्य विवक्षणे एकः पूर्वपरयोः इत्यत्र एकग्रहणस्य वैयर्थ्यम् अत आह एक इति पश्यन्तु ननु विधेय विशेषण विवक्षा आवश्यकी अन्यथा सुध्युपास्यः इत्यत्र अनन्तयकाराद्यापत्तेः भिन्नमित्यत्र नकारद्वयवत् अन्येषामपि आपत्तेः एकः पूर्वपरयोः इत्यत्र एकग्रहणञ्च स्थानिभेदात् आदेशभेदवारणायेत्यभिप्रेत्याह इदानीम् अस्माभिः एकग्रहणस्य किं फलमुक्तम् तत्र आद्गुणः इति सूत्रेण गुणः विधीयते अतः विधेयगत एकत्वस्य विवक्षावसादेव उपाइन्द्रः इत्यत्र एक एव आदेशः सिद्ध्यति एवं सिद्धे सति एकग्रहण सामर्थ्यात् विधेयगत संख्यायाः विवक्षा नास्ति इत्युच्यते इदानीं किमुच्यते एकः पूर्वपरयोः इत्यत्र एकग्रहणस्य अन्यत् प्रयोजनं वदति किं स्थानिद्वयमस्ति स्थानिद्वयसत्वात् आदेशद्वयवारणार्थम् एकग्रहणम् इत्येव वक्तव्यं नाम आद्गुणः सूत्रेण गुणः विधीयते विधेयगत एकत्वस्य विवक्षावसादेव एकः एव आदेशः सिद्ध्यति तत्र पुनः तद्वारणार्थम् एकग्रहणम् इति प्रयोजनं न वक्तव्यम् इति वदति पश्यन्तु एकः पूर्वपरयोः नाम प्रथमतः एकः नियमः निराकृतः पुनः तदेव वदति नाम विधेयगत एकत्वस्य विवक्षा अस्ति इति प्रतिपादयति पूर्वं विवक्षा नास्ति इत्युक्तं परन्तु विधेयगत एकत्वस्य विवक्षापि कर्तुं शक्या एकः पूर्वपरयोः इत्यत्र एकग्रहणञ्च नाम एकग्रहणं किमर्थमिति चेत् स्थानिभेदात् आदेशभेदवारणाय इत्यभिप्रेत्याह विधेये भेदकं तन्त्रम् अन्यत्र नियमो नहि पश्वेकत्वादिहेतूनाम् आश्रयणम् अनाकरम् गुणः इत्यत्र एकत्वविवक्षणेपि एकः गुणः आदेशः इत्युक्तौ एकस्मिन् स्थानिनि प्रवृत्त्या चारितार्थेन अपरस्मिन् स्थानिनि आदेशान्तरापत्तेः दुर्वारतया तद्वारणार्थम् एकग्रहणमिति भावः क्वचित् नाम अनुवादवाक्ये उत्पत्तिवाक्यगतधर्मविरुद्धविशेषणासत्त्वे तद्विशेषणं विवक्षितमित्यर्थः कुत्र भेदकं विशेषणं तन्त्रं विवक्षितं नाम आरम्भोक्तं खलु मया तन्त्रातन्त्रविचारः नाम तन्त्रं नाम विवक्षितम् अतन्त्रं नाम अविवक्षितम् विधेयविशेषणं विवक्षितम् इत्यस्तु तथापि अन्ततः अनुवाद्यस्य नियमो नहि अनुवाद्य विषये तावत् तादृश नियमः नहि नास्ति क्वचित् तन्त्रं क्वचित् न क्वचित् विवक्षा क्वचित् अविवक्षा कथं ग्रहेकत्वादो यः हेतुः ग्रहेकत्वाधिकरणे यः हेतुः वाक्यभेदादिः तस्य अत्र आश्रयणम् अनाकरम् नाम भाष्य विरुद्धम् अस्ति
कथं किं प्रमाणमुक्तम् उद्देश्यगत एकत्वसङ्ख्यायाः अविवक्षानियमे विवक्षानियमे उद्देश्यगतसङ्ख्यायाः अविवक्षा केषां मते मीमांसकानां मते उद्देश्यगतसङ्ख्यायाः विवक्षा इत्यत्र किमुक्तं द्वितीयं समाधानम् आर्धधातुकस्येड्वलादेः तत्र एकत्वविशिष्टं धातुं वलादित्वविशिष्टम् आर्धधातुकम् उद्दिश्य उद्देश्य विशेषणम् आर्धधातुकम् उद्दिश्य इडागमः विधीयते आर्धधातुकस्य विशेषणं किं वलादि वलादेरार्धातुकस्य इडागमः भवति अतः उद्देश्य विशेषणं विवक्षणीयं वा न वा इत्यत्र तेषां मते अविवक्षणीयमिति अस्माकं मते विवक्षणीयम् एकत्वविशिष्टं धातुं वलादित्वविशिष्टम् आर्धधातुकं च उद्दिश्य प्रत्यय इडागमादेः विधिसंभवादिति भावः अतः एवं किं जातं शुद्ध्युपास्यः इत्यत्र अनेक यकारवारणार्थं विधेयगतसंख्या विवक्षणीया तर्हि अयं दोषः अस्त्येव भिन्नः इत्यत्र कथं नकारद्वयलाभः इति चेत् नन्वेवं भिन्नः इत्यत्र नकारद्वयलाभो न स्यात् नन्वेवं नाम प्रथमतः भवता उक्तं मीमांसकमतं न परिपालनीयम् मीमांसकमतपरिपालने भिन्नः इत्यत्र विधेयगत एकत्वस्य विवक्षा स्वीकार्य नकारद्वयलाभः न भवति इति भवता एव उक्तं पुनः भवानेव इदानीं वदति राजकीयनायकवत् वदति अत्र न भवति एवं भवति इति तर्हि भिन्नः इत्यत्र का गतिः इति चेत् नन्वेवं भिन्नः इत्यत्र नकारद्वयलाभः न स्यात् अत आह रदाभ्यां वाक्यभेदेन नकारद्वयलाभतः क्षतिर्नैवास्ति तन्त्रत्वे विधेये भेदकस्य तु पश्यन्तु सूक्ष्मांशः क्षतिर्नैवास्ति तन्त्रत्वे तन्त्रं नाम विवक्षा तन्त्रत्वे नाम यदि विवक्षितत्वेपि क्षतिर्नास्ति कुतः रदाभ्यां वाक्यभेदेन अतः प्रथमतः कौण्डभट्टः निराकृतवान् मीमांसकमतं भिन्नः इत्यत्र नकारद्वयलाभः न भवति इति पुनः तेन किमाक्षिप्तं यदि एकत्वस्य अविवक्षा स्यात् शुद्धुपास्यः इत्यत्र अनेकयकारः स्यात् तेनैव उक्तं तर्हि तेन अपि समाधानं वक्तव्यं खलु सः किं वदति एकत्वस्य विवक्षा सत्त्वेपि न दोषः कुतः रदाभ्यां निष्ठातो नः पूर्वस्य च दः इत्यत्र चग्रहणात् वाक्यभेदः अस्ति अतः रदाभ्यां निष्ठातो नः इत्येकं पूर्वस्य च दः इत्यपरं वाक्यम् उभाभ्यां वाक्यभेदात् किं भवति नकारद्वयलाभः सिद्ध्यति रदाभ्यां वाक्यभेदेन नकारद्वयलाभतः क्षतिर्नैव इदं मुख्यं क्षतिर्नैवास्ति तन्त्रत्वे विधेये भेदकस्य तु चकारसूचितं नाम कुत्र चकारसूचितं सूत्रस्थं कः अर्थः निष्ठातस्य नकारः पूर्वस्य च नकारः इति वाक्यभेदमादाय नकारद्वयलाभः भवति अत्र व्याख्यानं वाक्यभेदाद् यदि ग्रहं सम्मार्ष्टि इत्यादौ एकत्वविवक्षणे ग्रहं समृज्यात् ग्रहं सम्मार्ष्टि इत्यत्र यदि एकत्वस्य विवक्षा स्यात् ग्रहं समृज्यात् तञ्च एकम् इति वाक्यभेदः यथा ग्रहं कति ग्रहाः नवग्रहाः नव दश दशापवित्रेण ग्रहं सम्मार्ष्टि दशग्रहाः यदि ग्रहं सम्मार्ष्टि इत्यत्र एकत्वस्य विवक्षा स्यात् एकस्यैव ग्रहस्य सम्मार्जनं स्यात् ग्रहं समृद्ध्यात् तं च एकं वाक्यद्वयं खलु ग्रहं समृद्ध्यात् तं च एकं यथा वाक्यभेदः आगतः तद्वदेव अत्रापि ग्रहं सम्मार्ष्टि इत्यादौ एकत्वविवक्षणे ग्रहं समृद्ध्यात् तं च एकमिति वाक्यभेदापत्तिरित्यर्थः विधेयविशेषणस्य विवक्षणेत्यर्थः
तदाभ्यां निष्ठातो नः पूर्वस्सृजितः इति सूत्रस्थ च शब्दसूचितम् इत्यर्थः। वाक्यभेदमिति अगत्या वाक्यभेदाश्रयणमिति। अगत्या गत्यन्तराभावात् वाक्यभेदः अवश्यं स्वीकर्तव्यः। गत्यन्तराभावः कथमागतः? क्षतिर्नैवास्ति तन्त्रत्वे। अतः अत्र मतभेद नागेशस्य कौण्डभट्टस्य मतभेदः वर्तते। अतः वाक्यभेदः अवश्यं स्वीकर्तव्यः इति। अत्र कथं सारः, कथं चिन्तनं कृत्वा श्वः वक्तव्यम्। अनन्तरं मैक् गत एकत्वस्य विवक्षा इति अन्ते वैयाकरणाः स्वीकुर्वन्ति। अतएव खलु अतएव खलु विधेयगत एकत्वस्य विवक्षा एव स्वीकुर्वन्ति वैयाकरणाः। तर्हि एकः पूर्वपरयोः इत्यत्र यत् उक्तम् एकग्रहण सामर्थ्यात् तत्तु वारितं खलु। एकग्रहणं किमर्थमिति प्रश्न द्विधा उक्तम्। नाम आद्गुणः इति सूत्रेण गुणः विधीयते। अतः विधेयगत एकत्वस्य विवक्षावशादेव स्थानिद्वये सत्त्वेपि एक एव आदेशे सिद्धे एकग्रहणं व्यर्थं सत् अयं नियमः अत्र न स्वीक्रियते। नाम विधेयगत एकत्वस्य विवक्षा नियमः अत्र नास्ति इत्युक्तम्। अनन्तरं किमुक्तम्? एकग्रहणं तदर्थं न द्वौ स्थानिनौ। अतः स्थानिद्वय सत्त्वात् आदेशद्वय निराकरणार्थम् एकग्रहणम् इति प्रश्नः। अतः तद् निराकृतम्। इदानीम् एतेषां प्रश्नः कः? वैयाकरणानां मते विधेयगत एकत्वं विवक्षणीयमेव वा? विवक्षणीयमेव। नाम कौण्डभट्टमतरीत्या भट्टोजीदीक्षितमतरीत्या च विधेयगतम् एकत्वं विवक्षणीयमेव। तर्हि भिन्नः इति कथं भवति इत्युक्ते क्षतिर्नैवास्ति तन्त्रत्वे वाक्यभेदेन सिद्ध्यति। यद्यपि वाक्यभेदः दोषः। एतत् विवक्षा इत्युक्ते पश्यन्तु, एकम् उदाहरणं वदामि। एकस्मिन् गृहे द्वौ भवतः, कश्चन गृहस्वामी अपि भवति। सः तत्रत्यम् अन्यतमम् उद्दिश्य वदति, भोः यदि अस्य व्याधिः स्यात्, यदि ज्वरः स्यात्, इदम् औषधं देयम्। तत्र द्विवचनप्रयोगं करोति। यदि अनयोः यदि व्याधिः स्यात् औषधं देयम्। अवगतं वा? गृहे द्वौ स्तः, चैत्रमैत्रौ। तत्र गृहस्वामी किं वदति? अनयोः यदि व्याधिः स्यात्, यदि ज्वरः स्यात्, इदम् औषधं देयम्। पश्यन्तु, द्वयोः ज्वरः एकस्मिन्नेव समये आयाति वा? एकस्य आयाति, एकस्य नायाति। परन्तु तेन द्विवचनं प्रयुक्तम्। अनयोः यदि व्याधिः स्यात्, तस्य तात्पर्यं किम्? अन्यतरस्य यदि ज्वरः आयाति चेदपि औषधं दातव्यमित्येव खलु। तत्र द्विवचनस्य अविवक्षा। भवतु वा? इदं वाक्यपदीय अस्ति। अनयोः द्वयोः यदि व्याधिः स्यात् इदम् औषधं देयम्। तत्र अनयोः इत्यत्र द्विवचनप्रयोगः कृतः। नाम उभयोः ज्वरः आयाति चेदेव इदम् औषधं दातव्यम्। अन्यतरस्य यदि ज्वरः भवति चेत् इदम् औषधं न दातव्यम् इति नियमः वा? न। तत्र द्विवचनस्य अविवक्षा। नाम अन्यतरस्य ज्वरः आगतश्चेदपि औषधं देयमेव। एवम् अन्यदुदाहरणमस्ति, आम्रफलं एनं भोजय। आम्रफलं एनं भोजय। अत्र बहु लभ्यते खलु, बङ्गाली, आम्रबङ्गाली सम्यक् भवति खलु। एकं दत्तम्, इतोपि स्वीकृतम्, इतोपि खादति। नाम एनम् आम्रफलम् इत्यत्र एकवचनमस्ति खलु। एकत्वस्य अविवक्षा। नाम यावद्भिः फलैः तृप्तिः जायते तावन्ति फलानि दातव्यानि खलु।
अतः एतद् विवक्षा विवक्षा लोकानुसारिण्यपि भवति। अवगतं वा? अतः अतएव उक्तं लक्ष्यानुसाराद् व्यवस्था। एवम् अवगतम्? ते प्रथमवर्षीयाः वा? रिसर्च् कुर्वन्तु, शोधयन्तु। पश्वेकत्वादिपदेन अत्र आदिपदेन ग्रहं समर्ष्टि इत्यस्य नाम ग्रहेकत्वाधिकरणं। ग्रहेकत्वाधिकरणं तत्र कुत्रापि नोक्तं पश्वेकत्वादिहेतूनाम् आश्रयेण मनाकरम्। आदिशब्देन ग्रहेकत्वाधिकरणं कस्य? उद्देश्यगत एकत्वसङ्ख्यायाः अविवक्षा। उद्देश्यगतं विशेषणं विवक्षणीयं वा न वा? तर्हि अत्र विधेये भेदकं तन्त्रम् अन्यतो इत्यत्र यत् ग्रहैकत्वादि अस्ति, अत्र आदिपदेन पश्वेकत्वादि तदेव लिखितं खलु। विधेये भेदकं तत्रम् अन्यत्र नियमो न हि ग्रहेकत्वादिहेतूनाम् आश्रयेण अनेकरम् अनाकरम्। अनाकरं तु भाष्यविरुद्धम् उभयमेव। पश्वेकत्वाधिकरणोक्त सिद्धान्तः एवं ग्रहेकत्वाधिकरणोक्त सिद्धान्तः। एवम् अन्यत् सूत्रमस्ति उपेयिवान् अनश्वान् अनूचानश्च। तत्र अस्ति, श्वः पठामः। तत्र किमपि अस्ति उपेयिवान्, तत्र उपा इत्यस्य अविवक्षा ईयिवान्, तत्र उपा इत्यस्य अविवक्षया ईयिवान् इत्यपि रूपाणि सिद्ध्यन्ति। तत्र उपा सूत्रे उपात्तम् उपा इति। कुत्रोक्तं विवक्षानक अविवक्षा इति? प्रयोगान् दृष्ट्वा ईयिवान् समीयिवान् इत्यस्ति। अतः उपा इत्यस्य विवक्षा। श्वः आगमनसमये तस्यादित उदात्तमर्थः स्वं सूत्रे किमस्ति इति सम्यक् एकत्र विलिख्य आगच्छन्तु। एका च उपदेशे अनुदात्तात् अचः इति एकत्वविवक्षावशात् इति पङ्क्तिरस्ति। तस्यादित उदात्तमर्थः स्वं एका च उपदेशे अनुदात्तात् उपेयिवान् अनश्वान् अनूचानश्च। उपेयिवान् इति सूत्रं समानकर्तृकयोः पूर्वकाले। तत्र वृत्तिः कथमस्ति इति विलिख्यानयन्तु। तत्रैव अस्ति सर्वोऽपि विषयः। एवम् इतोपि अस्ति वा अत्र सन्देहः? परन्तु अयं ग्रन्थः कथं भवति इत्युक्ते अवगमनमिव भाति। पद्मपत्रमिवाम्भसा, पद्मपत्रे जलं भवति, एवं क्रीडति, एवं कुर्मश्चेत् पतति। एवं न तस्य अद्य पठित्वा श्वः पठित्वा 5 दिनानि क्रमशः यदि पठामश्चेदपि 6ठे दिने न पठामश्चेत् रामार्पणम्, बुद्धो न भवति। एवं न वा? क्रमशः दिनत्रयं पठामः, 4थे दिने न पठामश्चेत् स्वस्ति प्रजाभ्यः, अयं गच्छति, न तिष्ठति। अनन्तरप्रकरणं किं पठितम् अद्य? अभेदैकत्वसङ्ख्या। वृत्तिप्रसङ्गादिति। अत्र वृत्तिः नाम वृत्ति पूर्वं संख्याप्रसङ्गः आगतः। संख्याप्रसङ्गः नाम अभेदैकत्वसङ्ख्याप्रसङ्गः। वृत्तिप्रसङ्गः नाम वृत्तिः नाम समासवृत्तिः। समासश्चतुर्थेति प्रायोवादस्तथा परः इत्यस्ति खलु। तत्र समासः चतुर्विधः भवति। प्रायोवादः यद्यपि अविभावसमासः, तत्पुरुषमासः, बहुव्रीहिसमासः, द्वन्द्वसमासः। अविभावसमासे कस्य पदस्य प्राधान्यं? पूर्वपदार्थप्रधानः अविभावः, उत्तरपदार्थप्रधानः तत्पुरुषः, अन्यपदार्थप्रधानः बहुव्रीहिः, उभयपदार्थप्रधानः द्वन्द्वः इत्यस्ति। तत्र सामर्थ्यं द्विविधम्, एकार्थीभावरूपसामर्थ्यं, विपेक्षावरूपम्। एकार्थी इत्यत्र कः प्रत्ययः? क्षिप्रत्ययः। क्षिप्रत्ययः कस्मिन् अर्थे भवति?
अभूतद्भावे एकम् उदाहरणं वदन्तु। अग्निः करोति, एवं समीचीनं। माली करोति, शुक्ली करोति। अतः एकार्थी भावो नाम समीचीनं। क्षिप्रत्यान्तः इत्युक्तम् अर्थः वक्तव्यः खलु, वशः वदन्तु। एकार्थी भावः। समासो नाम समसनं समासः नाम एकीकरणं, संक्षेपेण कथनम्। यदि एकार्थी भावो नाम चिन्तितं कः, पृथक् उपस्थितानां पदानां समुदायशक्त्या विशिष्टार्थबोधकत्वम् इति। नाम यत्र समासः भवति इत्युक्ते तत्र एकार्थी भावसत्त्वे एव समासः भवति। व्यपेक्षा कुत्र भवति? वाक्ये भवति। नाम नाम समासे विशिष्टशक्तिं नाङ्गीकुर्वन्ति नैयायिकाः, व्यपेक्षावादिनः नैयायिकाः भवन्ति। इदानीम् अत्र पूर्वं चिन्तितं खलु, समासस्य उदाहरणं किम् इत्युक्तं? राजपुरुषः, राज्ञः पुरुषः राजपुरुषः। पीताम्बरः, पीतम् अम्बरं यस्य सः पीताम्बरः। चित्राः गावः यस्य सः चित्रगुः। पश्यन्तु, लक्षणं सम्यक् पश्यन्तु। पृथक् उपस्थितानां पदानां समुदायशक्त्या विशिष्टार्थबोधकत्वम् इत्युक्तम्। पीतम् अम्बरं यस्य, राज्ञः पुरुषः, चित्राः गावः यस्य, पृथक् उपस्थितानि पदानि सन्ति। अयम् एकार्थी भावसमासः कुत्र कुत्र भवति? कुत्र कुत्र भवति एकार्थी भावसमासः? पुरुत्तद्धित समास एकशेष सनाद्यन्त धातुरूपासु पंचषु वृत्तिषु भवति। किं? कृत्तद्धित समास एकशेष सनाद्यन्त धातुरूपासु। अतएव कृद्वृत्तिः, तद्धितवृत्तिः, समासवृत्तिः इत्यस्ति खलु। अतः सर्वत्रापि एकार्थी भावः अपेक्षितः। एवं यदि सर्वत्रापि एकार्थी भावः अपेक्षितश्चेत् एकार्थी भावस्य किं लक्षणमुक्तम् इदानीं? पृथक् उपस्थितानां पदानां समुदायशक्त्या विशिष्टार्थबोधकत्वमिति। लिखन्ति वा? लिखन्तु। पृथक् उपस्थितानां पदानां पृथक् उपस्थितानां पदानां समुदायशक्त्या विशिष्टार्थबोधकत्वम्। पृथक् उपस्थितानां पदानां समुदायशक्त्या विशिष्टार्थबोधकत्वम्। राजपुरुषः, पीताम्बरः, चित्रगुः इत्यादि स्थलेषु पृथक् उपस्थितानि पदानि सन्ति। समुदायशक्त्या विशिष्टार्थोऽपि आयाति। पीतम् अम्बरं यस्य सः पीताम्बरः, पीताम्बरवान् कः? इदानीम् एवं स्थिते तद्धितः अस्ति। उदाहरणम् औपगवः। कः अर्थः? उपगोः अपत्यम् औपगवः। तत्र पृथक् उपस्थितानि पदानि न सन्ति। सन्ति वा? किं पदम्? उपगु। तर्हि तत्र कथम् एकार्थी भावः भवितुमर्हति? अवगतम्? पृथक् उपस्थितानि पदानि न सन्ति इति कृत्वा तत्र कथम् एकार्थी भावः भवितुमर्हति? एकार्थी भाव अभावे वृत्तिः न भवति। तद्धितवृत्तिः नाम तद्धितप्रत्ययः। एवं कृत् प्रत्ययेषु करोति इति कृत् नाम क्विप्रत्ययान्तः, क्विप्रत्ययान्तं रूपमिदं। तर्हि तत्रापि पृथक् उपस्थितानि पदानि न सन्ति खलु। तर्हि कथम् एकार्थी भावः इति चेत् तत्र उपगोः अपत्यमित्यर्थे तत्र भाविनि काले प्रत्ययस्य उत्पत्तिः भवति इति विचिन्त्य प्रकृतिः या वर्तते उपगु इत्यत्र एकार्थी भावरूपसामर्थ्यम् आरोपणीयम्। भाविनि काले प्रत्ययस्य उत्पत्तिः भवति इति कृत्वा प्रकृतौ एव एकार्थी भावरूपसामर्थ्यम् आरोपणीयम्। इदानीम् एकार्थी भावरूपसामर्थ्यम् आरोपितं खलु।
एवञ्च इदम् आरोपितम् एकार्थीभावरूपसामर्थ्यम् आदाय प्रत्ययः प्रवर्तते। प्रत्ययः प्रवृत्तः खलु। इदानीम् एकार्थीभावः कुत्र अस्ति? प्रकृतौ। प्रत्ययोत्पत्तेः परं प्रकृतिनिष्ठम् एकार्थीभावरूपसामर्थ्यम् उभयत्र प्रकृतिप्रत्ययसमुदाये विश्राम्यते। अवगतं वा? उपगु इत्यत्र भाविनिकाले प्रत्ययस्य उत्पत्तिः भवति इति मत्वा प्रकृतौ एव एकार्थीभावरूपसामर्थ्यम् आरोपणीयम्। अतः आरोपितम् एकार्थीभावरूपसामर्थ्यं स्वीकृत्य प्रत्ययस्य उत्पत्तिः भवति। प्रत्ययोत्पत्तेः परं प्रकृतो एकार्थीभावः अस्ति खलु। प्रकृतिनिष्ठम् एकार्थीभावरूपसामर्थ्यम् उभयत्र प्रकृतिप्रत्ययसमुदाये विश्राम्यते। एवं कृद्वृत्तौ अपि क्विप् स्थलेपि अन्या गतिर्नास्ति। अतएव शेखरादिषु किं लिखितं? यत्किञ्चित् पदजन्या इति अर्थवर्णनं कृतम्। अतः एकार्थीभावरूपसामर्थ्यं सर्वत्रापि भवति। अनन्तरं समासे शक्तिः अस्ति वा न वा? अनन्तरं भेदः संसर्गः उभयं वेति वाच्यव्यवस्थिते इति भेदः समासार्थः, संसर्गः समासार्थः, उभयं समासार्थः इत्यपि निरूपितम्। एवं जहत्स्वार्थावृत्तिः अजहत्स्वार्थावृत्तिः इत्येवं रूपेण तत्र लक्षणानि निरूपितानि। एवं स्थिते राजपुरुषः इत्यस्ति। राज्ञः पुरुषः राजपुरुषः। राज्ञः पुरुषः इति लौकिकविग्रहवाक्ये, राजन्यस् पुरुषासु इति अलौकिकविग्रहवाक्ये षष्ठी इति सूत्रेण तत्पुरुषसमासे समासत्वात् कृत्तद्धितसमासाश्च सूत्रेण प्रातिपदिकसंज्ञायां सुपोधातु प्रातिपदिकयोः सूत्रेण सुपः लुकि प्रथमानिर्दिष्टं समासोपसर्जनं सूत्रेण राजन्नित्यस्य उपसर्जनसंज्ञायाम् उपसर्जनं पूर्वं सूत्रेण तस्य पूर्वनिपाते तत्र नकारस्यापि लोपः कर्तव्यः। राजन्यस् पुरुषासु खलु। नकारस्य केन सूत्रेण? सूत्रेण प्रातिपदिकसंज्ञायां विशिष्टात् सुपि राजपुरुषः इति रूपं सिद्ध्यति। इदं समासवृत्तिः, समासवृत्तिः। विग्रहवाक्यं कथमस्ति? राज्ञः पुरुषः। राज्ञः इत्यत्र विभक्तिश्रवणमस्ति, पुरुषः इत्यत्र विभक्तिश्रवणमस्ति। समासे कृते तु समुदायात् विभक्तिश्रवणमस्ति, एवं न वा? समासे कृते सति पुरुषपदात् विभक्तिश्रवणमस्ति, उपसर्जनपदे विभक्तिश्रवणमस्ति वा? नास्ति। तर्हि तत्र संख्याभानम् अस्ति वा न वा? तत्र संख्या भासते वा न वा? संख्या भासते इति वक्तुं न शक्यते। कुतः? तत्र लुक् कृतः। तर्हि सर्वथा संख्याप्रतीतिरेव न भवति इत्यपि वक्तुं न शक्यते। कुतः? प्रातिपदिकं सत्वं। सत्वं नाम लिङ्गसंख्यान्वययोग्यत्वम्। अतः सत्वरूपं प्रातिपदिकमस्ति इति कृत्वा अवश्यं विभक्त्या भाव्यम्। तर्हि उपसर्जनपदार्थे संख्याभानं भवति वा न वा इति प्रश्नः। इत्युक्ते उपसर्जनपदार्थे नाम प्रकृते राज्ञी संख्याभानम् अस्ति। तस्याः नाम किं? संख्यायाः अभेदैकत्वसंख्या। अभेदैकत्वसंख्या विचारः कुतः प्रवृत्तः? समासे उपसर्जनपदार्थे संख्याभानम् अस्ति इत्येतदर्थम् इदं प्रकरणं प्रवृत्तम्। एवम् अवगतम्? अतः उपसर्ज न केवलम् अत्र, सर्वत्र समासेषु उपसर्जनपदार्थे संख्याभानं भवत्येव। तर्हि संख्याभानं भवत्येव इत्युक्ते राजपुरुषः इत्यस्ति। राज्ञः पुरुषः वा, राज्ञोः पुरुषः वा, राज्ञां पुरुषः वा, नाम एकत्वस्य द्वित्वस्य त्रित्वस्य उपसर्जनपदार्थे संख्याभानमस्ति इत्युक्तं खलु। तत्र एकत्वसंख्या भवति वा, द्वित्वसंख्या भवति वा, त्रित्वसंख्या भवति वा इति प्रश्नः। एवम् अयं नियमः अस्ति, अयं संशयः अस्ति।
राज्ञः पुरुषः भवति वा राज्ञोः पुरुषः भवति वा राज्ञां पुरुषः वा भवति वा अतः एकत्वसंख्या भासते वा द्वित्वसंख्या भासते वा त्रित्वसंख्या भासते वा अथवा संख्या सामान्यं भासते वा इति अस्ति। तर्हि तत्र किम् अधिकरणं दत्तं दृष्टान्तत्वेन अभेदेकत्वसंख्यायाः वृत्तौ भानमिति स्थितिः। किं प्रमाणं? कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते। वृत्तौ समासवृत्तौ अभेदेकत्वसंख्यायाः भानं नाम अभेदेकत्वसंख्या वृत्तौ उपसर्जनपदार्थे भासते इत्यर्थः। तत्र किं प्रमाणम्? कपिञ्जलाधिकरणं। कपिञ्जलाधिकरणं नाम कपिञ्जलान् आलभेत। तत्र कपिञ्जलान् आलभेत इत्यत्र आलम्भनं कर्तव्यं। तत्र आलम्भनं त्रयाणां भवितुमर्हति, चतुर्णां भवितुमर्हति, पञ्चानामपि भवितुमर्हति। तर्हि त्रयाणां भवति वा, चतुर्णां भवति वा, पञ्चानां भवति वा इत्यत्र विचिकित्सा। एवं गणना अस्ति खलु, एकः द्वौ एवमित्येवम्। अतः कपिञ्जलान् इत्यत्र कः प्रत्ययः श्रूयते? शश् प्रत्ययः। तेन बहुत्वं खलु बोध्यते। अतः बहुत्वगणनायां प्रथमतः त्रित्वस्यैव उपस्थितिः, एव न वा? बहुत्वगणनायां प्रथमतः त्रित्वस्यैव उपस्थितिः भवति। अतः प्रथमातिक्रमे कारणाभावः। अयं न्यायः कपिञ्जलाधिकरणसिद्धन्यायः। बहुत्वगणनायां त्रित्वस्यैव प्रथमम् उपस्थितिः इति कृत्वा चतुर्णां पञ्चानां वा आलम्भनं न भवति, त्रित्वस्यैव त्रयाणामेव आलम्भनं भवति इति सिद्धान्तितं। तद्वदेव प्रकृते एकत्वस्य द्वित्वस्य त्रित्वस्य वा भानं भवति इत्युक्ते प्रथमातिक्रमे कारणाभावात् एकत्वसंख्यायाः एव भानं भवति। एवम् अवगतं खलु? इदानीं जिज्ञासा तथैव अस्ति। राज्ञः वा राज्ञोः वा राज्ञां वा अस्ति खलु? तत्र व्याख्यानं पश्यामः। वृत्तिप्रसङ्गात् तत्र तत्र इतोपि पक्षाः सन्ति। एक पक्षत्रयमस्ति। संख्या सामान्यं भासते, संख्या विशेषः भासते, संख्यापि न भासते। तत्तु श्वः पश्यामः। तत्र वृत्तिप्रसङ्गात् तत्र अभेदेकत्वसंख्या प्रतीयते इति सिद्धान्तं दृष्टान्तेन प्रतिपादयति। अभेदेकत्वसंख्यायाः वृत्तौ भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते। व्याख्यानं पश्यन्तु। वृत्तिप्रसङ्गात् इति वस्तुतः वृत्तिरेवेति नात्र अतीव प्रयत्यते इति समनन्तरग्रन्थे वृत्तिपदस्य उपादानात् तत्प्रसङ्गात् इत्यर्थः। तत्र नाम वृत्तौ नाम वृत्तिप्रसङ्गात् तत्र अस्ति खलु, तत्र नाम वृत्तौ, वृत्तौ नाम उपसर्जनपदे तत् अभेदेकत्वसंख्यते। अयमर्थः राज्ञः पुरुषः इत्यादौ वाक्ये उपसर्जनार्थकबोधकानां राज्ञः इत्यादीनां विभक्त्यन्तत्वेन वाक्यमस्ति खलु राज्ञः पुरुषः, तत्र उपसर्जनपदार्थे विभक्तिरस्ति। तत्र विभक्तेः श्रवणमस्ति, सुस्पष्टं श्रवणमस्ति। समासे सत्येव लुक् जातः। अतः राज्ञः इत्यादीनां विभक्त्यन्तत्वेन विभक्तिश्रवणमस्ति। इदानीं दधि इत्यस्ति। दधि का विभक्तिः? दधि दधिनी दधीनि, दधि दधिनी दधीनि। तत्र प्रथमा वा द्वितीया वा कथं वक्तुं शक्यते? यं राजपुरुषः इत्युक्तं तत्रापि सन्देहः। राज्ञः पुरुषो वा राज्ञोः पुरुषो वा राज्ञां पुरुषो वा? दधि इत्युक्ते यत्र विभक्तिः भवति तत्र क्लेशः नास्ति, यत्र विभक्तिः न भवति तत्रैव क्लेशः खलु। अत्र वाक्ये राज्ञः इत्यत्र विभक्तिः अस्ति इति कृत्वा तत्र क्लेशः एव नास्ति। समासे सत्येव तदर्थसंख्या विशेष विशिष्टार्थबोधकत्वं शेष्यति। वृत्तौ तु
उपसर्जन पदार्थे विभक्त्यभावेन समासे जाते सति राजपुरुषः इत्यत्र उपसर्जन पदार्थे विभक्तेरभावेन संख्याविशेषाणां तत्तद्रूपेण अप्रतीतेः संख्याविशेषाणां नाम द्वित्वस्य वा त्रित्वस्य वा एकत्वस्य वा तत्तद्रूपेण प्रतीतिः नास्ति ज्ञानं नास्ति तत्र उपसर्जन तर्हि तत्र सुतरां न भवति वा इत्युक्ते सुतरां भवति तत्र उपसर्जन पदार्थानां सत्वभूतत्वात् सत्वं नाम अविस्मर्तव्यं यत्र प्रातिपदिकं सत्वं भवति नाम सत्वं नाम लिङ्गसंख्यान्वययोग्यत्वम् अतः लिङ्गं भवति संख्या अपि तत्र भवति अतः उपसर्जनपदं किं राजन्निति इदं प्रातिपदिकं सत्वरूपं प्रातिपदिकं भवति इति कृत्वा अवश्यं तत्र विभक्त्या भाव्यमेव सत्वभूतत्वात् संख्यायोगावश्यकत्वात् सामान्यसंख्यारूपं सर्वसंख्याविशेषणं सर्वसंख्यासंसर्गरूपं सर्वसंख्याक्रोडीकारकं विद्यते इति अभ्युपगन्तव्यं तदेव च अभेदेकत्वं द्वित्वादि प्रतिपक्षं हि एकत्वं द्वित्वादि अपावर्तनात् न समस्त संख्याभेद स्वीकार समर्थम् इदं तु अभेदेकत्वं सर्वसंख्यानुयायी अतः तत्र सर्वसंख्याभानमस्ति इत्येकः पक्षः एकत्वस्यैव भानमस्ति संख्या सामान्यं भासते इति नाम समेषां तत्र भानमस्ति इत्यत्र किं प्रमाणम् अभेदेकत्वसंख्यायाः यथौषधरसाः सर्वे मधुन्याहितशक्तयः अविभागेन वर्तन्ते संख्यां तां तादृशीं विदुः तत्र किमुच्यते तत् भवति खलु मधु संस्कृते किमुच्यते आङ्ग्ले किमुच्यते हनी पाट् वा यत्र मक्षिकयुक्ताः भवन्ति तत्र किं भवति औषधिविशेषाः भवन्ति तत् समस्त पदार्थे एव औषधिविशेषाः भवन्ति तत्र एकस्मिन् अंशे एव औषधिविशेषः भवति इति वक्तुं विविच्य पार्थक्येन प्रदर्शयितुं न शक्यते समुदाये एव औषधिगुणाः वर्तन्ते एवं न वा यथा औषधिरसाः सर्वे मधुनि आहितशक्तयः आहितः नाम स्थापितः तत्र समुदाये एव शक्तिः अस्ति अविभागेन वर्तन्ते तत्र अस्मिन्नेव अंशे औषधिगुणः अस्ति अस्मिन्नेव अंशे गुणः अस्ति इति विविच्य प्रदर्शयितुं न शक्यते तत्र कारिकां व्याख्यानं पश्यामः यथा माक्षिके मधुनि माक्षिकः इति नाम माक्षिके मधुनि बहु पुष्परसाः समर्पितस्वरूपाः विवेकेन न लक्ष्यन्ते तद् अन्यत्र गत्वा मधु स्वीकृत्य एकत्र स्थापयन्ति खलु अथ च तत्तद्रूपेण रसाः विद्यन्ते न तु स्वरूपनाशं नष्टाः अतएव मधुनः कारणभूतरसानुगुण्येन तत्तद्रोगादिनाशकत्वम् किमपि शरीरे असौकर्यम् अस्ति चेत् मधु स्वीकुर्वन्तु इति वदन्ति खलु अतः अविभागे तत्र बहवः औषधिगुणाः भवन्ति इति तथैव मधुस्थानीयः कः उपसर्जनपदार्थः मधुस्थानीये उपसर्जनपदार्थे एकत्वादि संख्याविशेषाः विवेकेन न लक्ष्यन्ते एकत्वादि संख्याविशेषाः एकत्वं द्वित्वं नाम एकत्वेन भानं द्वित्वेन भानं त्रित्वेन भानं विविच्य न भासन्ते यथा माक्षिके मधुनि अवगतं वा अतः मधुस्थानीये उपसर्जनपदार्थे एकत्वादि संख्याविशेषाः विवेकेन न लक्ष्यन्ते तत्र तु सन्निधाप्यन्ते अतएव सति निमित्ते तत्तद्रूपेण प्रतीयन्ते
इति। अतः संख्या अभेदैकत्वसंख्यायाः वृत्तो भानमिति स्थितिः कपिञ्जलालम्भवाक्ये त्रित्वं न्यायात् यथोच्यते। संख्याविशेषाणाम् अविभागेन सत्वं नाम अविभागेन नाम विभागरहितेन सत्वं अभेदैकत्वसंख्या उक्तं च वाक्यपदीये यथौषधरसाः सर्वे मधुन्याहितशक्तयः अविभागेन वर्तन्ते संख्यां तां तादृशीं विदुः इति। बुभुक्षितं न प्रतिभाति किञ्चित् भवतां मुखेषु ज्ञायते। अस्तु, एतावत्पर्यन्तं किमपि सन्देहः अस्ति चेत् किमपि वदन्तु। एतावत्पर्यन्तं कः भागः अस्माभिः अधीतः, अत्र के विषयाः आगताः? शोधच्छात्राः, भवतां नाम किं भोः? उत्तमभूषणः। कस्मिन् विषये शोधः? तत्तु शोधप्रबन्धः महाभाष्ये समर्थानिकम्। अत्र विषयसम्बद्धः अस्ति समर्थानिकं। समर्थपदविधिः खलु? समर्थपदविधिः महत्त्वपूर्णः योगः। भवतां योगदानमपि महत्त्वपूर्णः स्यात्। कुत्र सम्पादनं वा अध्ययनं? कः भागः जातः अत्र इदानीं? अभेदैकत्वसंख्या कुतः आरम्भणीया? तदा तु उत्तरपदे विभक्तिः अस्ति, परन्तु तथा संख्या उत्तरपदं नाम पुरुष इति वदति। पुरुषपदे सत्यं सत्यं तस्य शास्त्रीयं नाम अन्यद् वर्तते। समासे चरमावयवे रूढम् उत्तरपदम्। उत्तरपदं नाम समासे चरमावयवे रूढम्। तत्र तु विभक्तिः दृश्यते इति कृत्वा संख्यायाः प्रतीतिः अस्ति, परन्तु उपसर्जने तत्र विभक्तिः नास्ति। विभक्त्यभावात् संख्यायाः प्रतीतिः न भवति। तदर्थं तत्र संख्या भवति वा न वा, संख्याभानं भवति वा न वा इति शङ्कायाम् अभेदैकत्वसंख्या निर्णयः अत्र आगच्छति। अतः अभेदैकत्वसंख्या भवति। एवञ्च उपसर्जनपदार्थः संख्यावान् भवति। उपसर्जनपदार्थः संख्यावान् भवति। सर्वत्र वृत्तौ समासेषु उपसर्जनपदार्थः संख्यावान् भवति। अभेदैकत्वसंख्या नाम तत्र किं प्रमाणम्? कपिञ्जलाधिकरणम्। एवञ्च आहत्य अद्य कति अधिकरणानि आगतानि? कति अधिकरणानि? 3 नामानि? पश्वेकत्वाधिकरणं, गृहेकत्वाधिकरणं, कपिञ्जलाधिकरणम्। एव न वा? तत्र स्फोटः अस्ति। स्फोटः जातः वा भवतां? स्फोटेपि अधिकरणानि सन्ति। देवताधिकरणं, तत्रापि अधिकरणानि आगतानि। एवञ्च किं यदस्ति कपिञ्जलाधिकरणम्। अत्र कः विषयः?
त्रयाणां ग्रहणं कर्तव्यं वा चतुर्णां वा पञ्चानां तत्र त्रयाणाम् एव ग्रहणं भवति कुतः नाम प्रथमोपस्थितिः आ, त्रयाणामेव वर्तते इति गणनायां प्रथमोपस्थितिः त्रित्वस्यैव तस्य एव कुतः कपिञ्जलान् इत्यत्र शश् प्रत्ययः अस्ति बहुवचनम् अतः गणनायां त्रित्वस्यैव प्रथमोपस्थितिः अनन्तरमेव अनन्तरसङ्ख्यायाः अतः प्रथमादिक्रमे कारणाभावात् त्रित्वस्य त्रयाणामेव आलम्बनं कर्तव्यम् इति कुतो न प्रथमादिक्रमे कारणाभावः कुतो न प्राग्रीश्वरान् निपाताः इदानीं भवता किं पृष्टं प्रथमातिक्रमे कारणाभावः इति न्यायः वैयाकरणानां मते अस्ति वा नास्ति वा अस्ति नाम प्राग्रीश् तस्य आशयः कः चेत् प्रथमातिक्रमे कारणाभावः इत्येकः न्यायः व्याप्तिन्यायः इत्यपरः न्यायः तदेव खलु मनसि व्याप्तिन्यायस्य आश्रयणं भवति वा प्रथमादिक्रमे कारणाभावात् यत्र समन्वयः अस्माभिः कर्तव्यः तादृशस्थलेषु प्रथमादिक्रमे कारणाभावः भूषणसारे प्रथमादिक्रमे कारणाभावः इति न्यायः आश्रितः मञ्जूषायां नागेशेन वस्तुतस्तु व्याप्तिन्यायस्यैव आश्रयणम् तत्र प्रमाणान्यपि सन्ति निजौ चत्वार एकाचः इत्यादीनि सूत्राणि प्रदर्शितानि तत्तु मञ्जूषारीत्या भवति अत्र पूर्वं यः भेदः आगतः विधेयगत एकत्वं विवक्षणीयमेव इति कौण्डभट्टस्य दीक्षितस्य आशयः नागेशस्य आशयः भिन्नः वर्तते एवं भूषणसाररीत्या आश्रयणीयः सति विरोधाभावे यत्र विरोधः स्यात् तत्र व्याप्तिन्यायस्यैव अनन्तरं किं किं राज्ञोः पुरुषः इत्यत्र तत्र संशयः अस्ति खलु राजपुरुषः इत्युक्ते संशयः जिज्ञासा ज्ञायते राज्ञः पुरुषः इति वा राज्ञोः पुरुषः इति वा राज्ञां पुरुषः इति वा इति ग्रन्थे अस्ति अतः जिज्ञासायाः समाधानं वक्तव्यम् अतः द्वित्वस्यापि भानं भवेत् त्रित्वस्यापि भानं भवेत् परन्तु तद्बोधकः विभक्तिः तत्र नास्ति द्वित्वबोधकः विभक्तिः अस्ति वा राजपुरुषः इत्यत्र बहुत्वबोधकः विभक्तिरस्ति वा अतः तद्भानं कथं भवति अतः द्वित्वस्य भानं कथं भवति त्रित्वस्य भानं कथं भवति इत्येवं रूपेण विशेषजिज्ञासा ज्ञायते सामान्यज्ञानं प्रति विशेषज्ञानं कारणम् दण्डीपुरुषः इति ज्ञानं प्रति दण्डज्ञानं कारणम् इति निरूपयति वस्तुतस्तु विशेषैव जिज्ञासैव नानुभवसिद्धा वस्तुतस्तु जिज्ञासा एव न अनुभवसिद्धा इति अन्ते ग्रन्थे लिखति नाम राज्ञः पुरुषो वा राज्ञोः पुरुषो वा राज्ञां पुरुषो वा इति विशेषजिज्ञासैव न उदेति अनन्तरं अस्माकं भूषणं भवन्ति भूषणं व्याकरणभूषणं अन्यः श्वः यत् सूत्राणि उक्तानि खलु तत्र विलिख्य आनेतव्यं श्वः सायङ्काले वा रात्रौ वा एकेकेन सर्वं पठनीयम् ओपेन् बुक् सिस्टम् भवति खलु तत्र समन्वयः कर्तव्यः कः
किं वदति अत एव अन्यथा सर्वमागतं खलु तस्य कः अर्थः एव न वा तत्सर्वं वक्तव्यम् आम् अनन्तरम् उपसर्जनपदे संख्यायाः भानं भवति वा अथवा न भवति संख्यानिर्णयः इति प्रकरणम् आरब्धं तत्र राज्ञः पुरुषः राजपुरुष कथं वक्तुं शक्यते राजपुरुषः इत्यत्र विभक्तिः लुकालुक्तः खलु यदि प्रथमा विभक्तिः स्यात् राज्ञः पुरुषः इत्येव भवति भवताम् आशयः कः राजपुरुषः इत्यत्र उत्तरपदे विभक्तिरस्ति पूर्वपदे प्रथमा विभक्तिरस्ति इति एवं न वा अस्ति विद्यते अतः तत्र संख्यायाः भानं न स्वतः एव न भवति इति चेत् तथा वक्तुं न शक्यते यतोहि अत्र सुपः लुक् जातः अतः प्रातिपदिकं सत्वमेव भवति इति कृत्वा अत्र संख्यायाः भानमपि भवति परन्तु उपसर्जन पदेपि एवं संख्यायाः भानं भवति इति सिद्ध्यति एतेन तदेव उक्तम् अतः उपसर्जनं संख्यावान् भवति इति वक्तुं शक्यते तदेव ग्रन्थे दत्तं तदेव उक्तं भवतापि राजपुरुषः इत्यत्र पुरुषः उत्तरपदे प्रथमा विभक्तिरस्ति उपसर्जनपदे संख्याभानं नास्ति लुकालुप्तः अस्ति प्रातिपदिकं सत्वं भवति अतः सत्वं भवति इति कृत्वा कथञ्चित् विभक्त्या भाव्यम् अतः तत्र संख्याभानं भवति वा न वा इत्येव प्रश्नः तदेव भवता अनूदितम् अतः संख्याभानम् अस्ति किञ्च अयम् अभेदैकत्वसंख्यानिर्णयः केवलं वैयाकरणानां मते एव अस्ति इतरेषां मीमांसकानां वा नैयायिकानां मते वा नास्ति इदानीं संख्याविवक्षानिर्णयः आसीत् खलु तत्र मीमांसकानां मते नैयायिकानां मते वैयाकरणानां मतेपि स च व्यवहारः अस्ति परन्तु अभेदैकत्वसंख्या व्यवहारः तावत् केवलं वैयाकरणानामेव अस्ति नैयायिकानां मीमांसकानां नास्ति अतः उपसर्जनपदं संख्यावान् भवति इति उपसर्जनपदं संख्यावान् भवति किं तत्र अन्यः सन्देहः अस्ति सम्यक् मया चिन्तितं भवता उक्तं किं बुद्धम् अद्य अस्मिन् पाठे किम् अवगतं तत् वक्तुं तदर्थम् उक्तम् अनुवदति समीचीनं समीचीनं दधिमतु इत्यादौ लुप्तविभक्तेः स्मरणादेव समासे चेत् समासे भवति चेत् उपसर्जनपदार्थे संख्याभानं भवति केवलं दधि मधु इत्यादौ लुप्तस्मरणादेव परन्तु यः लुप्तस्मरणं न जानाति ततः अपि बोधः भवति लुप्तस्मरणम् अजानतोऽपि अवगतम् कुतो न असाधु शब्देषु यथा शक्तिः अङ्गीक्रियते अपभ्रंशेषु शक्तिः अङ्गीक्रियते दधि तत्र एका विभक्तिरस्ति विभक्तिः लुप्ता समोर्नपुंसकादिति विभक्तिः लुप्ता तत्तु प्रकरणं द्रष्टव्यं खलु यत्र एकम् इदानीं सैन्धवमानया
युद्धार्थं गच्छति लवणमानयति चेत् नाशः भोजनं करोति सैन्धवमानय अश्वमानय चेत् भोजनस्य नाशः अतः प्रकरणं दृष्ट्वा खलु अत एव शब्दार्थस्य अनवच्छेदे विशेषस्मृतिः हेतवः संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गं शब्दस्यान्यस्य सन्निधिः सामर्थ्यमोचति देशः कालो व्यक्तिस्वरादयः शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः। इदम् अस्माकं लोके पश्यामश्चेत् अध्यापकस्य सविधे गन्तव्यम् अध्यापकः भवति खलु तत्र गन्तव्यम् अध्यापकः यदि कुपितः वर्तते अस्माभिः गम्यते वा प्रकरणं द्रष्टव्यम् आनन्देन सन्ति वा कोपेन सन्ति वा एवं खलु दृष्ट्वा गन्तव्यम् अतः प्रकरणमपि द्रष्टव्यं लोके। परिशेषन्यायः नाम कः परिशेषन्यायः श्रुतं खलु भवतां नाम किमस्ति विश्वरूपः अस्ति अत्र कक्षायां विश्वरूप एव सज्जनः इत्युक्ते कः अर्थः मया नोक्तं प्रमाणं तैरेव उक्तं खलु अतः विश्वरूपः सज्जनः इत्युक्ते अन्ये डैश भवद्भिरेव उक्तं परिशेषः अनुक्त्वापि प्रदीयते राज्ञः ज्येष्ठभार्या समीचीना इत्युक्ते द्वितीयभार्या असमीचीना परिशेषन्यायः। महोदय वृक्षः च लताः च शाखाः च वृक्षश्च लताश्च शाखाश्च वृक्षलता शाखाः भवति द्वन्द्वसमासे पुनः वृक्षाश्च लताश्च शाखाश्च वृक्षलताः शाखाः भवति तत्र वृक्षपदोत्तरं कस्य संख्यायाः भानं भवति कथं ज्ञायते तदेव संख्या वृक्षाश्च इत्यत्र तत्रे खलु भानम् एकस्य वा द्वयोः वा बहूनां वा भवता किं सिद्धरूपमुक्तं वृक्षश्च इति एकवचनान्तेन उक्तम् अनन्तरम् उक्तं यत्र प्रयोगे बहुवचनं श्रूयते बहुत्वं तु स्वतः अस्ति एव यत्र तद्बोधकपदं नास्ति भवता स्वयम् उक्तं वृक्षश्च लता च शाखा च इति तत्र विभक्तेः भानं नास्ति वृक्षा शाखा लता इत्युक्तं तत्र बहुवचनबोधकम् अस्ति तत्र बहुवचनस्य प्रयोगः यत्र तद्बोधकपदं नास्ति तत्रैव क्लेशः अवगतं वा वृक्षाः इति प्रथमा बहुवचनं यदि समासपदं ज्ञात्वा कथं ज्ञायते केवलं यदि एवं तिष्ठति वृक्षलता शाखाः तस्य वृक्षलता शाखाः इत्युक्ते तत् बहुवचनमेव शाखाः भवताम् आशयः उपसर्जनपदार्थे संख्याभानं नास्ति खलु अत्र कथं संख्याभानं भवति वा न वा संख्याभानं भवति एकत् संख्या सामान्यमेव भासते तद् उदाहरणानि श्वः आयान्ति सूत्राणि भवन्ति पर्पादिभ्यष्ठनु किं सूत्रं पर्पादिभ्यष्ठनु कथम् एतत् संख्या ज्ञानं भवति पर्पेण चरति पर्पिकः पङ्गुः एवं रोड् मध्ये एवं गच्छति खलु पर्पेण चरति तत्र पर्पाभ्यां चरति पर्पेण चरति पर्पैः चरति तत्र कथं प्रत्ययः भवति एवं इतोपि बहूनि सूत्राणि सन्ति तत्र श्वः पश्यामः अतः तादृशस्थलेषु प्रमाणमस्ति चेत् अस्माभिः स्वीकर्तव्यम् अन्ततः गत्वा अस्माकं हस्ते एकं समाधानम् अभिधानं दृष्ट्वा अथवा अनभिधानात् अनभिधान ब्रह्मास्त्रमिति वदामः तादृशप्रयोगः अस्ति वा इदानीं वक्ष्यमाणा इत्यस्ति वक्ष्यमाणा इत्यत्र टाप् भवति वा ङीप् भवति वा
हित्वा तु उगित्वा च ङी प्राप्तः अतः ङी कुतो न भवति चित्तसिद्धान्तकौमुद्यां बहु बहु समाहितम् लाश्रमनिबन्धकार्यं नादेशानाम् अलश्मश्चानचौ इत्येवं रूपेण तत्र शेखरे किं वदति सत्यभिधाने तापाभाव्यम् नागेशः लिखति सति अभिधाने तापाभाव्यं वक्ष्यमाणा तादृशप्रयोगस्य अभिधानं स्यात् ताप्रत्ययेन भावति सर्वस्यापि प्रयोगस्य अभिधानं द्रष्टव्यम् शिष्टप्रयोगः द्रष्टव्यः के शिष्टाः पाणिन्यादयः तदा भोजनसमयः नवदनसमयः अस्ति इतोपि गन्तव्यं वा अलं वा अलं वा गन्तव्यम् अलम् अतिविस्तरेण बुभुक्षितं न प्रतिभाति किञ्चित् खलु बुभुक्षितं न प्रतिभाति किञ्चित् आहारव्यवहारेभ्यः त्यक्तलज्जा अतिसुखी भवेत् स्मरन्ति जानन्ति आहारव्यवहारेभ्यः त्यक्तलज्जा अतिसुखी भवेत् इदानीं विश्वरञ्जन खलु विश्वरञ्जनः अस्ति भूषणः अस्ति समीचीनमित्राणि अयं विश्वरञ्जनः भूषणसकाशात् 100 रूप्यकाणि स्वीकृतवान् अर्जेण्ट् अस्ति रीचार्ज् करणीयं श्वः दास्यामि इति स्वीकृतवान् अनन्तरम् अयं किं करोति प्रत्यर्पयति प्रत्यर्पणार्थं गच्छति मित्रं खलु बेस्ट् फ्रेंड्स् खलु 100 रूप्यकाणि स्वीकरोमि वा न वा स्वीकरोमि चेत् सः किं चिन्तयति इति विचिन्त्य सः मास्तु मास्तु कस्य नष्टं तस्यैव खलु नष्टं व्यवहारः आहारे नाम विश्वरञ्जनस्य विवाहः भविष्यति अस्मान् सर्वान् आह्वयति एवं तत्र बहु सम्यक् करोति पायसं करोति बहु मिष्टान्नं बहु करोति एकवारं मया पायसम् एतावत् स्वीकृतम् अस्ति काश्यो अस्ति बादाम् अस्ति सर्वम् अस्ति इतोपि किञ्चित् पृच्छामि वा न वा पृच्छामि चेत् परिवेषकः किं चिन्तयति अयं बहु खादति इति न पृच्छामि चेत् कस्य नष्टं ममेव नष्टं खलु आहारे व्यवहारे त्यक्तलज्जा अतिसुखी भवेत् एवं आहार व्यवहारेभ्यः बहुवचनमस्ति खलु विद्यायामपि नाम कश्चन सामान्यविषयः नावगतः अहं पृच्छामि चेत् अन्ये किं चिन्तयन्ति पृच्छामि वा न वा न पृच्छामि चेत् कस्य मम एव आहारव्यवहारेभ्यः त्यक्तलज्जा अतिसुखी भवेत् अतएव भाष्यकारः किं ब्रवीति कश्चित् अर्थैरुज्यते अपरेण कश्चित् अर्थैः युज्यते एकं वाक् पूर्वमपि एकमस्ति समानानाम् ईहमानानाम् अधीयानानां कैश्चित् अर्थैः युज्यते अपरेण कुतः स्वाभाविकम् एकः आम्रवृक्षः अस्ति तत्र कतिपय फलानि मधुराणि भवन्ति कतिपय फलानि आम्राणि भवन्ति कुतः स्वभावः अतः आहार व्यवहारेभ्यः त्यक्तलज्जा अतिसुखी भवेत् न स्वीकर्तव्यं तदुपरि न त्यक्तव्यम् अस्तु श्वः आगमनसमये सूत्राणि विलिख्य आगच्छन्तु श्वः एतत् तद्वारा एकवारं पुनः कुर्मः श्वः अपि एतद्वयप्रकरणमेव पुनः चिन्तनं कुर्मः परश्वः नूतनं प्रकरणं प्रति गच्छामः निरुबद्धं सुबद्धं भवति श्वः कदा मध्याह्ने एव सार्थयति वा यथाग्नेर्दाहिका शक्ति
रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।